ॐ सहनावतु सहनौ भुनक्तु सहवीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिश्शान्तिश्शान्तिः अथ पुरुषोह वै नारायणो कामयत प्रजासृजेयेति नारायणात् प्राणो जायते मनः सर्वेन्द्रियाणि च खं वायुर्ज्योतिरापः पृथिवी विश्वस्य धारिणी नारायणात् ब्रह्मा जायते नारायणादुद्रो जायते नारायणादिन्द्रो जायते नारायणाप्रजापतिप्रजायते नारायणाद्वादशादिच्या रुद्रावसवः सर्वाणि च छन्दांसि नारायणादेव समुत्पद्यन्ते नारायणात् प्रवर्तन्ते नारायणेत् प्रलीयन्ते एतद्ऋग्वेदशिरोधीते अथ नित्यो नारायणः ब्रह्मा नारायणः शिवश्च नारायणः शक्रश्च नारायणः द्यावा पृथिव्यौ च नारायणः अधश्च नारायणः अन्तर्बहिश्च नारायणः अन्तर्बहिश्च नारायणः नारायण ये वेदगुं सर्वं यद्भूतं यच्च भव्यं निष्कळङ्को निरञ्जनो निर्विकल्पो निराख्यातशुद्धो देव एको नारायणः न द्वितीयोऽस्ति कश्चित् एवं वेद ओमित्यग्रे व्याहरेत्तु नमैति पश्चात्तु नारायणायेत्युपरिष्ठात्तु ओमित्येकाक्षरं नमैति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदं यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रुवन् सर्वमायुरेति विन्दते प्राजापत्यं रायस्पोषं गौपत्यं ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुतैति एतत् सामवेदशिरोधीते प्रत्यगानन्दं ब्रह्मपुरुषं प्रणवस्वरूपम् अकार उकारो मकार इति ताने कथा समभरत्तदेतदोमिति यमुक्त्वा मुच्यते योगी जन्मसंसारबन्धनात् ॐ नमो नारायणायेति मन्त्रोपासकः वैकुण्ठभुवनं गमिष्यति तदिदं पुण्डरीकं विज्ञानघनं तस्मात् तडिदाभमात्रं ब्रह्मण्यो देवकी पुत्रो ब्रह्मण्यो मधुसूदनैति सर्वभूतस्थमेकं वै नारायणं कारणपुरुषमकारणं परं ब्रह्मोम् एतदधर्वणशिरोधीते प्रातरधेयानो रात्रिकृतं पापन्नासेति सायमधेयानो दिवसकृतं पापन्नासेति तत्सायं प्रातरधेयानः पापो अपापो भवति माध्यञ्जनमादित्याभिमुखो धीयानः पञ्चमः पातकोपपातकात् प्रमुच्यते सर्ववेदपारायणपुण्यं लभते नारायणसायुज्यमवाप्नोति श्रीमन्नारायणसायुज्यमवाप्नोति एवं वेद इत्युपनिषत् ॐ सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः शान्तिः शान्तिः